ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तत्थितप्रकरणस्य अपत्याधिकारप्रकरणे भवामः। अस्य प्रकरणस्य 30 पाठः गतपाठः अस्माकं क्रमे प्रवृत्तः। तस्मिन् 30 पाठे वयम् आदौ सूत्रं पठितवन्तः उपकादिभ्योऽन्यतरस्यामद्वन्द्वे इति। तत्र उपकादिगणे पठिताः सन्ति ये शब्दाः तेभ्यः गोत्रप्रत्ययस्य बहुत्वे विवक्षिते लुग् वा नाम विकल्पेन लुग् भवति, द्वन्द्वे अपि अथवा अद्वन्द्वे। तत्र क्रमशः रूपाणि उपकलमकाः औपकायनलामकायनाः इति, भ्राष्ट्रककपिष्ठलाः भ्राष्ट्रकीकापिष्ठलयः इति, ततश्च उपकाः औपकायनः लमकाः लामकायनः इत्यादीनि रूपाणि अस्माभिः साधितानि। ततः परम् आगस्त्यकौण्डिन्ययोरगस्त्यकौण्डिनच् इति सूत्रस्य तत्र अस्माभिः आरम्भः कृतः। तत्र आगस्त्यशब्दस्य कौण्डिन्यशब्दस्य च अवयवभूतः यः गोत्रप्रत्ययः स च अण् अपि च ऐ भवति, तस्य बहुत्वे विवक्षिते अथवा बहुवचने लुक् भवति। अवशिष्टः यः प्रकृतिभागः भवति तस्य तु यथासङ्ख्यम् अगस्ति कुण्डिनच् इति एतौ आदेशौ भवतः। तत्र अगस्त्यशब्दात् अणि सति ऋष्यन्धकवृष्णिकुरुभ्यश्च इत्यनेन अण् भवति, तस्य लुक् भवति। अगस्त्य इति या प्रकृतिः भवति तस्याः स्थाने अगस्ति इति आदेशः भवति। अतः बहुवचने अगस्तयः इति रूपं भवति। एवञ्च एकवचने आगस्त्यः, द्विवचने आगस्त्यौ, बहुवचने च अगस्तयः एवं रूपं भवति। एवमेव इति एतावान् विचारः अस्माभिः गते सूत्रे कृतः। तत्र आगस्त्यकौण्डिन्ययोरगस्त्यकौण्डिनच् इत्यस्य सूत्रस्य द्वितीयं यद् उदाहरणं वर्तते कुण्डिनाः, तस्य सिद्धिः कर्तव्या अस्ति। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थम् आसीत्: अगस्त्यशब्दादृश्यणो लुक् प्रकृतेरगस्त्यादेशः इति। इतः अग्रे अधुना पठनीयम् अस्ति। एवञ्च अपत्याधिकारप्रकरणस्यास्य तत्र 31 पाठः अधुना भवत्यारब्धः। तत्र कुण्डिनस्य गोत्रापत्यानि इत्यस्मिन् अर्थे तत्र ऋष्यन्धकवृष्णिकुरुभ्यश्च इत्यनेन सूत्रेण आदौ अण् प्राप्तः भवति, परन्तु गर्गादिगणे कुण्डिनशब्दः पठितः इति कृत्वा गर्गादिभ्यो ञङ् इत्यनेन सूत्रेण ञै प्रत्ययः भवति। समीचीनम्। तत्र यद्यपि प्रथमाविभक्तेः एकवचने सः शब्दः तथैव तिष्ठति, सः प्रत्ययः कुण्डिनशब्दात् ञै प्रत्ययः, आदिवृद्धिः भवति। कौण्डिनय भत्वात् नकारोत्तरवर्ती यः अकारः तस्य लुक् भवति। कौण्डिन्
या कौण्डिन्या इति रूपं सिद्ध्यति। तर्हि एकवचने कौण्डिन्यः, द्विवचने कौण्डिन्यौ इति रूपं भवति। एवं खलु? तत्र अग्रे नाम तत्र प्रकृतिभागः कः अवशिष्टः? कुण्डिन इत्येव खलु अवशिष्टः। बहुवचने तत्र एकवचने कौण्डिन्यः इति साधितं खलु इञै प्रत्यये सति, द्विवचने कौण्डिन्यौ इति साधितं। तत्र बहुवचने तावत् यः प्रत्ययः विहितः तस्य प्रत्ययस्य लुक् भवति इति खलु उक्तं। लुक् यदि जातः तर्हि निमित्तापाये नैमित्तिकस्याप्यपायः भवति। तर्हि तत्र कुण्डिन इत्येव शब्दः अवशिष्यते। समीचीनं। तस्य कुण्डिन इत्यस्य शब्दस्य अकारान्तस्य स्थाने एतेन सूत्रेण कुण्डिनच् इति आदेशः भवति। कुण्डिनच् इति आदेशे चकारः इति संज्ञकः वर्तते, तस्य कुण्डिन इत्येव अवशिष्यते। तर्हि कुण्डिन नाम चकारस्य इति संज्ञायाः अनन्तरमपि प्रकृतिः नाम मूलप्रकृतिः या अस्ति कुण्डिन इति, तस्याः स्थाने कुण्डिन इत्येव आदेशः खलु लब्धः। कः भेदः इति चेत् तत्र कुण्डिनचि अनुबन्धः चकारः स्थापितः। यद्यपि सत्यं कुण्डिन इत्येव तत्र कुण्डिन प्रकृतिः या अस्ति कुण्डिन, यस्मात् यस्याः ञै इति प्रत्ययः कृतः, तस्याः स्थाने कुण्डिनजादेशानन्तरमपि कुण्डिन इत्येव अवशिष्यते। चकारस्य तु इति संज्ञा भवति। तथापि यः आदेशः कृतः सः चिदादेशः वर्तते, तस्य चकारस्य इति संज्ञा वर्तते। अतः तस्य चकारस्य इति संज्ञाकारणात् स्वरे कश्चन भेदः भवति। चित्स्वराः अस्माभिः स्वरप्रकरणे पठिष्यन्ते। अतः चितम् आदेशं निमित्तीकृत्य अत्र चित्स्वरः कश्चन अपेक्षितः। तदर्थम् अत्र यः आदेशः विहितः सः चित्कृतः। तद्विषये स्वरप्रकरणे ज्ञास्यते विस्तरेण। अयमेव भेदः। समीचीनम्। अतः बहुवचने कुण्डिनाः इति प्रयोगः भवति। कुण्डिन इति अवशिष्यते, ततः सुप्रत्ययः, तस्य स्थाने जस् प्रत्ययः पूर्वसवर्णदीर्घादिकं कृत्वा कुण्डिनाः इति भवति। अतः रूपाणि एवं कौण्डिन्यौ कौण्डिन्यः कौण्डिन्यौ कुण्डिनाः, कौण्डिन्यं कौण्डिन्यौ कुण्डिनान्, एवं रीत्या तत्र अग्रेपि रूपाणि ज्ञातव्यानि। समीचीनं। कुण्डिनः कश्चन ऋषिविशेषः भवति इति अपि अस्माभिः ज्ञातव्यं। तस्य गोत्रापत्यानि अग्रे कुण्डिनाः भवन्ति, अथवा तत्र एकवचने द्विवचने कौण्डिन्यः कश्चन अथवा कौण्डिन्यौ कौचन भवतः इति। तत्र मम गोत्रम् अपि कौण्डिन्यगोत्रं भवति। अतः मया अद्य नाम पूर्वमपि अयं तु भवद्भिः सह स्वाध्यायः क्रियमाणः वर्तते। मयापि मद्गोत्रविषये विशिष्टा व्यवस्था ज्ञाता, यत् बहुवचने वयं कुण्डिनाः स्मः इति वक्तव्यम्। अहमेव चेत् अहं कौण्डिन्यः अस्मि, आवां चेत् आवां कौण्डिन्यौ स्वः। एतद्व्याजेन तत्र प्रयोगाः अपि अस्माभिः व्यवहारे आनेयाः इति कृत्वा ईषदुक्तम्। भवतु नाम। इदानीं तत्र
व्याख्याता किं कथयति अग्रे पश्यामः। यस्कादिभ्यो गोत्रे इत्यतः इत्यारभ्य, एवं किल, कानिचन सूत्राणि अस्माभिः अधुनैव पृष्ठे पठितानि खलु। तत्र यस्कादिभ्यो गोत्रे ञञोश्चेति पूर्वं पठितं, तथा अत्रिभ्रूकुत्सवसिष्ठगौतमाङ्गिरोभ्यश्च, ततः बह्वचञः प्राच्यभरतेषु नङ्गोपवनादिभ्यः तिकगितवादिभ्यो द्वन्द्वे उपगादिभ्योऽन्यतरस्यामद्वन्द्वे आगस्त्यकौण्डिन्ययोरगस्त्यकुण्डिनचू, ततः अग्रे सुपोधातुप्रातिपदिकयोः इति भवति। तत्तु अस्माभिः समासादिषु पठितं भवतु। कथयति यस्कादिभ्यो गोत्रे इत्यारभ्य, नाम इति सूत्रादारभ्य आगस्त्यकौण्डिन्ययोः इत्यन्तं द्वैतीयकं, नाम आगस्त्यकौण्डिन्ययोरगस्त्यकुण्डिनच इति सूत्रं यावत् द्वैतीयकं, नाम द्वितीये भवं द्वैतीयकं, नाम द्वितीयाध्यायस्थानि इमानि सूत्राणि अस्माभिः पठितानि। समीचीनम्। अग्रे कथयति, नाम अस्तु अग्रे वदिष्यामि। नाम एतावता अस्माभिः द्वितीयाध्यायस्य काचित् विशिष्टा व्यवस्था पठिता, द्वितीयाध्याये या उक्ता गोत्रप्रत्ययानां विषये। एवञ्च आगस्त्यकौण्डिन्ययोरगस्त्यकुण्डिनच इति सूत्रस्थः विशेषः अपि सम्पन्नः भवति। अधुना तावत् वयं तत्र अग्रे प्रविशामः। व्याख्याता कथयति अग्रे किं कथयति पश्यन्तु। अथ प्रकृतं चातुर्थिकं, नाम इदानीं पुनः अग्रे यद्वदन्नस्ति तत् चातुर्थिकम् इदानीम् आरभ्यते। नाम यत् प्रकृतम् इदानीम् अग्रे उच्यमानं वर्तते, यत् प्रवर्तते तत् चातुर्थिकं, चतुर्थे भवं चातुर्थिकम् इति, नाम चतुर्थाध्यायस्थं। तर्हि पुनः इतः पूर्वं भवन्तः द्रष्टुं शक्नुवन्ति, अस्माभिः उपगादिभ्योऽन्यतरस्याम् इति सूत्रस्य आरम्भः यत्र कृतः नैव, यस्कादिभ्यो गोत्रे इत्यतः पूर्वम् अस्माभिः चतुर्थाध्यायस्य सूत्रं पठितम् आसीत्, गृष्ट्यादिभ्यश्च इति। समीचीनं। 37 तत्सूत्रमासीत्। एतत् अग्रे सूत्रं यत् पठ्यमानं वर्तते तत् 37 सूत्रं वर्तते। समीचीनम्। अतः इदानीं पुनः वयं चतुर्थाध्यायोन्मुखाः भवामः। सूत्रमस्ति राजश्वशुराद्यत् इति। तत्र प्रथमं पदं वर्तते राजश्वशुरात् इति, पञ्चमी विभक्तेः एकवचनान्तं तद् वर्तते। ततः परं यत्, यत् इति प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं वर्तते। समीचीनं। राजा च श्वशुरश्च, श्वशुरश्च, राजश्वशुरं, राजश्वशुरं, श्वशुर इति शब्दः भवति खलु। राजा च श्वशुरश्च राजश्वशुरम् इतरेतरयोगद्वन्द्वः आश्रियते, तस्मात् राजश्वशुरात् इति। तस्यापत्यं समर्थानां प्रथमाद्वा तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च, एतत् सर्वमपि अत्र अधिक्रियते, लभ्यते। ततः व्याख्याता किं कथयति पश्यन्तु। राजन् शब्दात् श्वशुरशब्दश्च, श्वशुरशब्दाच्च, यतः मूले सूत्रार्थः न कृतः अतः व्याख्यात्रा मूले अनुक्तः विषयः उच्यमानः वर्तते। राजन् शब्दात् श्वशुरशब्दाच्च अपत्ये, नाम अपत्यार्थे यत् प्रत्ययः स्यात् इत्यर्थः। समीचीनं। नाम तस्यापत्यमिति सामान्यविधिना अणप्राप्तः, परन्तु अत्र
विशेषः अनयोः शब्दयोः विषये वर्तते। अत्र यत् इत्येव प्रत्ययः भवति इति तदेव अग्रे कथयन् अस्ति। क्रमेण अणियोरपवादः इति। तत्र राजन् इत्यस्मात् अण् प्राप्तः केन तस्यापत्यम् इत्यनेन। श्वशुर इत्यस्मात् तु इञ प्राप्तः कुतः यतः अकारान्तता वर्तते। कथं तत्र अत इञ इत्यनेन सूत्रेण सः अकारान्ते तत्सूत्रम् अकारान्तेभ्यः इञं करोति अतः। समीचीनम्। अग्रे कथयति तत्र वार्तिकम् एकम्। राज्ञो जाता वेवेति वाच्यम् इति। वार्तिकस्य पदपरिचयं प्राप्नुवन्तु। राज्ञः इति पञ्चमी विभक्तेः एकवचनं। राजन् इति शब्दस्य जातौ इति सप्तम्यन्तम्। एव इति अव्ययम् इति अव्ययं। वाच्यम् इति प्रथमान्तम्। नाम राजन् शब्दात् जात्यर्थे गम्यमाने एव तत्र जातिः यदा वाच्या भवति, जातिः यदा कथनीया भवति, तदा एव यत् इति प्रत्ययः भवतु। जात्यर्थः तत्र विशेषतया गम्यमानः स्यात् इति वार्तिककारेण कश्चन नियमः क्रियते। एवं खलु? अत्र प्रकृतिप्रत्ययसमुदायेन राजन् इति प्रकृतिः यत् इति प्रत्ययः तेन समुदायेन जात्यर्थः अवगम्यमानः स्यात्। तदेव व्याख्याता कथयति। जातिः समुदायवाच्या चेत् इत्यर्थः। एवं खलु? नाम प्रकृतिप्रत्यययोः समुदायेन यदि जातिः गम्यमाना अस्ति अथवा जातिः अवगम्यमाना भवति तर्हि एव राजन् शब्दात् यत् प्रत्ययः कर्तव्यः इति। समीचीनम्। इति कश्चन विशेषः अत्र उक्तः। इदानीम् अत्र अग्रिमं सूत्रम् उपादीयते। नाम अग्रिमं सूत्रं गृह्यते। तत्र वयं प्रथमं रूपं साधयिष्यामः। द्वितीयमपि यद्यपि साधयिष्यते, राजन् शब्दात् यत् इति प्रत्ययः क्रियते। तत्र राजन् यत् इत्यवस्थायाम् अस्माभिः समासेषु सूत्रं पठितं। नस्तद्धिते नान्तस्य भस्य टेर्लोपः स्यात् तद्धिते परतः। अत्र राजन् इति शब्दः नान्ततां भजते। समीचीनं। परतः यकारादिः प्रत्ययः अपि वर्तते यत्, अतः यचिभम् इत्यस्यापि अवसरः वर्तते। अतः राजन् इत्यस्य भसौञ्ञा भवति। भसौञ्ञत्वात् अत्र अस्य टेर्लोपः स्यात्। अन् भागः लुप्येत। अन् इति भागः यदि लुप्तः तर्हि साधनीयं यद्वर्तते राजन्यः इति लक्ष्यं तस्य सिद्धिर्न स्यात्, परन्तु राज्य इति स्यात्। प्रयोगः अपेक्षितः राजन्यः अपत्यार्थे। नाम अपत्यार्थे सति तत्र जातित्वं गम्यमानं स्यात् इत्यपि तत्र अतिरिक्तः अपि अर्थः तत्र वार्तिककृता उक्तः वर्तते। तर्हि तत्र नस्तद्धिते इत्यनेन प्राप्तः यः टिलोपः तद्वारणाय किं कर्तव्यं तदर्थम् अस्माभिः तत्र
षष्ठाध्यायः अधुना प्रवेष्टव्यः। इतः परं कानिचन सूत्राणि षष्ठाध्यायस्य वक्ष्यन्ते। तैः अन् अपि च इन् इत्यादि टीभागस्य प्रकृतिभावः करिष्यते। नाम नस्तद्धिते इत्यनेन सूत्रेण प्राप्यमाणः यः टिलोपः सः क्वचित् न भवति इति वक्ष्यते। तर्हि आयान्तु षष्ठाध्यायोन्मुखाः भवामः। अष्टाध्यायी पुरतः अस्माकम् अस्त्येव। तत्र चतुर्थः पादः वर्तते। चतुर्थस्यापि पादस्य 68-शततमं सूत्रं भवति ये चाभावकर्मणोः इति। प्रसङ्गः कः वर्तते? वयं च क्व स्मः इत्यपि बुद्धौ स्थापनीयं। समीचीनम्। ये इति प्रथमं पदं वर्तते। य इति अकारान्तस्य सप्तमी विभक्तेः एकवचनान्तम्। द्वितीयं च इति भवति। तत् अव्ययम् अस्ति। अभावकर्मणोः इति सप्तमी विभक्तेः द्विवचनान्तं रूपं भवति। भावश्च कर्म च भावकर्मणि, न भावकर्मणि अभावकर्मणि, तयोः भावकर्मणोः। सप्तमी विभक्तिः अस्ति इत्युक्तमेव। द्वन्द्वगर्भः नञतत्पुरुषसमासोऽत्र भवति। किञ्च एषा विषयसप्तमी नास्ति। नाम तस्मिन् इति निर्दिष्टे क्षन्तव्यः। निमित्तसप्तमी नास्ति तस्मिन् इति निर्दिष्टे पूर्वस्य इत्यस्याः परिभाषायाः अयं विषयः नास्ति। समीचीनम्। ततः अत्र किं किम् अनुवर्तते तद् विचारणीयमस्ति नितान्तं। तत्र व्याख्यातारं पश्यन्तु। अन् इति पूर्वसूत्रम् अनुवर्तते। साक्षात् इतः प्राक्तनं सूत्रमेव वर्तते। अव्यवहितं प्राक्तनं सूत्रं वर्तते। अन् तस्य अनुवर्तनं भवति। प्रकृत्यैकाच् इत्यस्मात् सूत्रात् प्रकृत्या इत्यनुवर्तते। भस्य इत्यस्य अधिकारः अस्ति एव। पुनः अङ्गस्य इत्यस्मिन् अधिकारे अपि इदं भवति। यतः षष्ठाध्यायस्य चतुर्थपादस्य आरम्भः अङ्गस्य इत्यनेन भवति। किं कथयति व्याख्याता? प्रकृत्यैकाच् इत्यतः प्रकृत्या इत्यनुवर्तते। अग्रे कथयति अङ्गाधिकारलब्धप्रत्ययः यकारेण विशेष्यते इति। एवं खलु? अतः अङ्गाधिकारे इदं पठितम्। अतः अङ्गाधिकारलब्धप्रत्ययः नाम अङ्गाधिकारात् लब्धः यः प्रत्ययः सः यकारेण विशेष्यते। अतः तदादिविधिः भवति इति। नाम यद्यपि प्रत्ययः अस्माकं कृते चतुर्थाध्यायात् लब्धः वर्तते कः यत्, परन्तु अङ्गाधिकारलब्धप्रत्ययः नाम अङ्गाधिकारसम्बन्धद्वारा प्रत्ययः यः उपस्थितः भवति इति। एवं खलु? यतः यस्मात् प्रत्ययः विधीयते तद् अङ्गं भवति इत्यपि वयं जानीमः एकं। परन्तु अङ्गाधिकारस्था ये चाभावकर्मणोः इति व्यवस्था अत्र चतुर्थाध्यायस्य यत् प्रत्ययस्य विषये अत्र प्राप्ता वर्तते अथवा अस्माभिः विधीयमाना वर्तते इति पङ्क्तेः आशयः स्पष्टः कर्तव्यः। तदादिविधिः भवति। कुतः? सप्तमी श्रूयते। अतः
तदन्तविधिं प्रबाध्य येन विधिस्तदन्तस्य इति तदन्तविधिं प्रबाध्य यस्मिन् विधिस्तदादावल्ग्रहणे इत्यनेन तदादिविधिः तत्र भवति इति तत्र स्थापनीयं बुद्धौ तदाह किमाह सूत्रार्थं पश्यन्तु। यादौ तद्धिते परे नाम यकारादिः तद्धितसंज्ञकः प्रत्ययः यदा परतः भवति तदा अन् नाम यः अन् वर्तते कस्यचित् शब्दस्य अन्ते टिभागरूपः अन् यः वर्तते सः प्रकृत्या स्यात् नाम प्रकृतिभावेन स्यात् नाम तस्य निर्विकाररूपेण अवस्थानं स्यात्। प्रकृतिभावः नाम निर्विकाररूपेण अवस्थानं। विकारः कः प्राप्यमाणः आसीत्? लोपः एव विकारत्वेन प्राप्यमाणः आसीत् एवं खलु। प्रकृत्या स्यात् न तु भावकर्मणोः इति। परन्तु भावकर्मणोः अर्थयोः गम्यमाने एषा व्यवस्था न भवति। तत्प्रत्युदाहरणम् अग्रे द्रक्ष्यते। तस्य भावः इत्यस्मिन् अर्थे अथवा तस्य कर्म इत्यस्मिन् अर्थे गम्यमाने एषः प्रकृतिभावः न भवति, अपि तु तदा तदा तस्य अनः लुगेव भवति, लोपः एव भवति इत्यर्थः। समीचीनम्। आम्, इदानीं रूपसिद्धिः कर्तव्या वर्तते। राजन्यः। समीचीनम्। तर्हि राजनशब्दात् यत् प्रत्ययः आदौ नस्तद्धिते इत्यनेन सूत्रेण नान्तस्य भस्य टेः लोपः अत्र प्रदर्शनीयः नाम प्रापणीयः। प्राप्तौ सत्यामेव तत्र ये चाभावकर्मणोः इत्यनेन तस्य नस्तद्धिते इति लोपस्य निषेधः अर्थात् प्रकृतिभावः भवति। अन् न लुप्यते इति यावत्। अतः राजन् या राजन्य सुप्रत्ययः सस्य ऋत्वविसर्गे सति राजन्यः इति रूपं तत्र सिद्धं भवति। व्याख्यातारं पश्यन्तु। क्षत्रियात् क्षत्रियायां स्वभार्यायां समुत्पन्नः क्षत्रियस्य भार्या का? क्षत्रिया एवं किल। स्वभार्यायां समुत्पन्नः भार्यायाम् उत्पन्नः राजन्यः सः राजन्यः भवति एवं खलु। इति धर्मशास्त्रेषु प्रसिद्धम्। एवं रीत्या धर्मशास्त्रेषु तत्र उक्तं वर्तते इति कथयति। यत्प्रत्यये प्रकृतिभावान् न टिलोपः नाम यत्प्रत्यये परतः अत्र प्रकृतिभावः सञ्जातः अतः नस्तद्धिते इत्यनेन टिलोपो न भवति इति। समीचीनम्। एवमेव द्वितीयः प्रयोगः मूले कृतः श्वशुर्यः। तत्र तु जातिविषयः नास्ति। तत्र तु सामान्येन श्वशुरस्य अपत्यं पुमान् श्वशुर्यः अर्थात् श्यालः एवं खलु। कस्यचित् श्वशुरः वर्तते तस्य अपत्यम् एवं खलु। तस्य अपत्यं श्वशुर्यः इति भवति। श्वशुर् इति शब्दात् यत् इति प्रत्ययः राजश्वशुराद्यतित्यनेन भसौञत्वात् श्वशुर इत्यत्र रेफोत्तरवर्तीयः अकारः तस्य यस्येति च इत्यनेन लोपः। अतः श्वशुर् या श्वशुर्या इति रूपं सिद्धं भवति। सुप्रत्यये सति श्वशुर्यः इति प्रयोगः सिद्धः भवति। समीचीनम्। सैव श्यालः अपि भवति नाम नामान्तरेण तस्य आख्यान्तरेण श्यालः इत्यपि संस्कृतवाङ्मये व्यवहारः भवति इति। परन्तु श्वशुरः तं श्यालः इति वक्तुं न शक्नोति। यस्य श्वशुरस्य पुत्रः सः अस्ति सः तं श्यालः इति वक्तुं शक्नोति इति लौकिकः व्यवहारः बहुभिरपि ज्ञायेत एव। सामान्येन स्मरणाय अत्र उक्तं तावदेव। ततः
किं कथयति व्याख्याता शूद्रादाविति मूले पश्यन्तु जातिग्रहणात् शूद्रादौ उत्पन्नः राजनः इति इत्युक्तं खलु नाम तत्र राज्ञो जातावेविति वाच्यम् इत्युक्तं खलु अतः नाम यदा क्षत्रियात् क्षत्रियायां भार्यायां कश्चन उत्पन्नः भवति तस्मिन्नेव क्षत्रियत्वम् इति मन्यते क्षत्रिये क्षत्रियत्वम् इति जातिः भवति एवं खलु तत्र क्षत्रियात् यदि यतः राजानः क्षत्रियाः भवन्ति खलु क्षत्रियात् यदि शूद्रायाम् अथवा वैश्यायाम् अथवा ब्राह्मण्यां कश्चन उत्पन्नः तस्मिन् क्षत्रियत्वं न भवति नाम क्षत्रियत्वजातिः न भवति इति अतः तत् कथयति मूले उक्तं जातिग्रहणात् शूद्रादौ उत्पन्नः तु राजनः भवति न तु राजन्यः इति तद्व्याख्याता कथयति क्षत्रियात् शूद्रायां वा तदन्यस्यां वा नाम शूद्रायाः अपेक्षयापि या भिन्ना वर्तते ब्राह्मणी वा अथवा वैश्या वा तदन्यस्यां वा अनूढायाम् उत्पन्नः पुनः सा भार्यापि नास्ति तस्य राज्ञः क्षत्रियात् क्षत्रियायां स्वभार्यायां यः उत्पन्नः सः एव राजन्यः क्षत्रियात् कस्याञ्चित् शूद्रायाम् अथवा तदन्यस्यां तत्रापि अनूढायामेव तेन सा न परिणीता नाम कानीन इव भवति सः उत्पन्नः तत्र क्षत्रियत्वं न भवति इति यतः धर्मशास्त्रस्य उपरि कश्चन नियमः उक्तः खलु क्षत्रियात् क्षत्रियायां स्वभार्यायाम् उत्पन्नः राजन्यः भवति इति धर्मशास्त्रेषु प्रसिद्धम् एवं रीत्या यत्र धर्मशास्त्रविरुद्धं भवति तत्र तु क्षत्रियजातित्वं न गम्यते इति तत्र स्पष्टता कर्तव्या तर्हि तत्र यत् प्रत्ययः अपि न भवति तर्हि तत्र किं रूपं भवति राजनः कथयति अणिरूपम् नाम तत्र अणिरूपं भवति तत्र राजन् इत्यस्मात् शब्दात् तस्यापथ्यम् इत्यनेन अण एव भवति यत् न भवति कुतः यतः तत्र अपेक्षितजातित्वं न लभ्यते अतः एवं किल इदानीम् अत्रापि राजन् अण पर्जन्यवल्लक्षणप्रवृत्त्यादिवृद्धिः भवति राजन् अ इत्यत्रापि न स्तद्धिते इति न लोपः प्राप्तः एव खलु भवति वा न वा न लोपः यदि स्यादत्र तर्हि राज न लोपः न टिलोपः टिभागः च अन् इत्येतावान् टिलोपः यदि जातः तर्हि राजः इति अनिष्टः प्रयोगः स्यात् अजातौ प्रयोगः राजनः इति अपेक्षितः तर्हि तदर्थं किं कर्तव्यं यत्तु सूत्रमधुनैव पठितम् अस्माभिः ये चाभावकर्मणोः तेन तु यकारादौ प्रत्यये परतः एव अन् इत्यस्य प्रकृतिभावः भवति अत्र तु यकारादिप्रत्ययः परतः नास्ति अत्र तु राजन् शब्दात् अण इति प्रत्ययः यः विहितः सः तु अकारादिः प्रत्ययः अस्ति अतः कथम् अत्र टिलोपः वारणीयः तदर्थं कथयति व्याख्याता पश्यन्तु तत्र न स्तद्धिते इति टिलोपे प्राप्ते नाम
सूत्रमारभ्यते। नाम इदानीम् अस्माभिः ये चाभावकर्मणोः इत्यतः प्राक्तनं सूत्रं यद् अष्टाध्याय्यां वर्तते तत् सूत्रं पठ्यते। एवं खलु? मूले तत्र सूत्रारम्भः अपि कृतः अन् इत्युक्त्वा। अष्टाध्यायीं पुरतः संस्थाप्य सूत्रक्रममपि पश्यन्तु, सूत्रार्थमपि अवगच्छन्तु। अन् इति प्रथमान्तं पदं भवति। तत्र एतत् सूत्रं प्रति इनण्यनपत्ये कथयति व्याख्याता, पश्यन्तु। इनण्यनपत्ये इत्यतः अणित्यनुवर्तते, नाम अण इत्यस्य अनुवर्तनं भवति। ततः प्रकृत्यैकाच् इत्यतः प्रकृत्या इति च प्रकृत्यैकाच् इत्यतः प्रकृत्या इत्यपि अनुवर्तते। भस्य इति अधिकारः अत्र भवति, अङ्गस्य इत्यपि अधिकारः अत्र भवति, नाम सः अपि अधिकारः अत्र लभ्यते। तदाह अणीति नाम सूत्रार्थं पश्यन्तु। अणि अन् प्रकृत्या स्यात्, नाम अणिपरतः यः अन् वर्तते सः प्रकृत्या स्यात्, नाम प्रकृतिभावं प्राप्नोति इति। तेन सिद्ध्यति प्रयोगः राजनः, अतः एव कथयति उपरि इति टिलोपो न। नाम राजनः इत्यस्मिन् उदाहरणे अन् इत्यस्य सूत्रस्य प्रवृत्तिः अपि दर्शिता, अतः तत्र टिलोपः न भवति, राजनः इत्येव अवशिष्यते। एवमेव वृत्तिकारेण तत्र अन्यानि अपि उदाहरणानि उक्तानि। साम्नः इदं सामनः, वैमनः, सौत्वनः, जैत्वनः इत्यादीनि उदाहरणानि तेनापि तत्र प्रदत्तानि वर्तन्ते। समीचीनं। ततः मूले कथयति, व्याख्याता कथयति आदौ राज्यमिति, तत्र मूले कथयति अभावकर्मणोः किम् अधुना ये चाभावकर्मणोः इत्यत्र अभावकर्मणोः इति यदुक्तं तस्य प्रयोजनं दर्शयति। एवं खलु? कथयति तत्र मूले राज्ञः कर्म भावो वा राज्यम् इति। एवं खलु? तत्र गुणवचनब्राह्मणादिभ्यः कर्मणि ष्यञ् इति एकं सूत्रं वर्तते। तेन सूत्रेण ष्यञ् इति प्रत्ययः भवति इति कथयति व्याख्याता। गुणवचनब्राह्मणादिभ्यः कर्मणि ष्यञ् इति ष्यञ्। समीचीनं। ष्यञः य इत्येव अवशिष्यते। पर्जन्यवल्लक्षणप्रवृत्त्या य राजन् इत्यत्र आदिवृद्धिरपि भवति। ष्यञ् इत्यत्र ष इत्यस्य शः प्रत्ययस्य इत्यनेन इतसंज्ञत्वात् लोपः भवति। अन्त्यः यः ञ इति वर्णः तस्यापि इतसंज्ञत्वात् लोपः भवति, हलन्त्यम् इति। अत्र यकारादिः प्रत्ययः परतः वर्तते, तथापि राजन् इत्यस्य यः अन् इति टिभागः तस्य प्रकृतिभावः भवितुं नार्हति। कुतः? अभावकर्मणोः इति निषेधात्। यतः अत्र राज्ञः भावः इति अर्थः भवति, अथवा राज्ञः कर्म इति अर्थः भवति, अथवा राज्ञः भावः इति वा अर्थः भवति। नाम तयोः अर्थयोः अत्र ष्यञ् इति प्रत्ययः विहितः वर्तते। अतः एतादृशे अर्थे गम्यमाने तु तत्र अन् इत्यस्य लोपः एव भवति, प्रकृतिभावः न भवति। अतः किमवशिष्यते? राज य राज्य सुप्रत्ययः, तस्य स्थाने अं नपुंसकलिङ्गे पूर्वरूपं राज्यम् इति रूपं तत्र सिद्धं भवति। समीचीनम्। इति तत्र कश्चन विशेषः अस्य सूत्रस्य विषये अत्र उक्तः। समीचीनम्। एतेन अस्माभिः अन् अपि च
ये चाभावकर्मणोः इति अष्टाध्यायीस्थं सूत्रद्वयं पठितम्। इदानीं वयम् अन् इति सूत्रं पठितवन्तः खलु। अष्टाध्यायीं पश्यन्तु। अन् इत्यतः अपि प्राक्तनं सूत्रं पठिष्यामः। प्रक्रियानुरोधेन ग्रन्थकारेण षष्ठाध्यायस्य सूत्राणि गृह्यमाणानि वर्तन्ते। यद्यपि अष्टाध्याय्याः क्रमस्तु संयोगादिश्च अन् ये चाभावकर्मणोः इत्येवं रूपेण वर्तते। अस्माभिः यत्र कौमुद्यामादौ ये चाभावकर्मणोः इति आदौ पठितं, ततः अन् इति पठितम्। अधुना अग्रिमं सूत्रं यत् पठ्यमानं वर्तते तद् अन् इति सूत्रादपि प्राक्तनं सूत्रं वर्तते। समीचीनम्। अतः प्रसङ्गवशात् कानिचन तत्र प्रकृतिभावविधायकानि सूत्राणि षष्ठाध्यायस्थानि अधुना पठ्यमानानि वर्तन्ते ग्रन्थकारेण। तत्र अग्रिमं सूत्रं भवति संयोगादिश्च इति। सूत्रे द्वे पदे स्तः संयोगादिः इति। संयोगादिः इति प्रथमाविभक्तेः एकवचनान्तं रूपं भवति। च इति तत्र अव्ययपदं भवति। समीचीनं। तत्रोच्यते विग्रहः क्रियते संयोगः आदिः, सः संयोगादिः बहुव्रीहिः वर्तते। समीचीनं। कथयति व्याख्याता इन् प्रकृत्येति नाम सूत्रार्थः उक्तः मूले पश्यन्तु। तत्र सूत्रार्थं द्रक्ष्यामः। ततः पूर्वं व्याख्यात्रा अनुवृत्तिविचारः यः कृतः सः आवश्यकः। ततः सूत्रार्थः कथं लब्धः इति पूर्णतया स्पष्टता भवति। कथयति सः एव इनण्यनपत्ये इत्यतः प्रकृत्यैकाच् इत्यतश्च तदनुवृत्तेरिति भावः। नाम सूत्रार्थं पश्यन्तु अधुना। इन् प्रकृत्या स्यात् अणिपरे। तर्हि अस्मिन् सूत्रार्थे इन् कुतः अनुवृत्तः इति चेत् इनण्यनपत्ये इत्यतः। इन् अणि अनपत्ये इति तस्य विग्रहः भवति। प्रकृत्या इति कुतः अनुवृत्तं पदम् इति चेत् प्रकृत्यैकाच् इत्यतः अनुवृत्तम्। अणि इति कुतः अनुवृत्तम् इति चेत् इन् अणि अनपत्ये इत्यस्मात् सूत्रादेव, अर्थात् इनण्यनपत्ये इत्यस्मात् सूत्रादेव अणि इत्यपि अनुवृत्तम्। समीचीनम्। अतः संयोगादिश्च इत्यस्य सूत्रार्थः संयोगादिः यः इन् नाम पूर्णतया सूत्रार्थः इत्थं ज्ञातव्यः खलु। संयोगादिः यः इन् सः इन् प्रकृत्या तिष्ठति नाम प्रकृतिभावेन तिष्ठति। तस्य लोपः न भवति। कदा? यदा तस्मात् परतः अण् प्रत्ययः भवति। समीचीनं। तर्हि निमित्तानि ज्ञातानि खलु। इन् इत्यस्मात् पूर्वं संयोगः अपेक्षितः, नाम सः इन् संयोगादिः अपेक्षितः। तस्य आदौ संयोगः अपेक्षितः कयोश्चित् वर्णयोः। संयोगश्च कः इति वयं जानीमः। हलोनन्तरः संयोगः। अस्माच्च इनः परतः नाम इन् इत्यस्मात् परतः अण् इति प्रत्ययः अपेक्षितः भवति इति शेषपूर्णेन सूत्रार्थः व्याख्यातः, सूत्रार्थः कृतः वर्तते। नाम संयोगादिः यः इन् सः प्रकृत्या अर्थात् प्रकृतिभावेन तिष्ठति यदा तस्मात् परतः अण् इति प्रत्ययः भवति तदा। समीचीनम्। ततः कथयति अग्रे उदाहरणं ददाति। चक्रिणः अपत्यं चाक्रिण इति।
इदमुदाहरणं साधनीयं वर्तते। कथयति व्याख्यातः अग्रे, इनण्यनपत्ये इत्यत्र अनपत्ये इति पर्युदासादप्राप्तिः। नाम इनण्यनपत्ये इति सूत्रं यद् अष्टाध्याय्यां संयोगादिश्च इत्यतः पूर्वं पठ्यते, तेन तु अनपत्ये इत्युच्यते, परन्तु अपत्यार्थेऽपि भवतु, परन्तु अपत्यार्थेऽपि क्व भवतु, नाम संयोगादिः यः इन् तस्यैव अणिपरतः प्रकृतिभावः भवतु, तदर्थम् इदं सूत्रम् अत्र आरब्धं वर्तते। समीचीनं। तर्हि उदाहरणं पश्यन्तु। तत्र चक्रिणः अपत्यं चाक्रिणः, तर्हि तत्र चक्रिन् मूलशब्दः कः भवति? चक्रिन्, तस्य अन्ते इन् अस्ति खलु। कथं सः इन् लब्धः? अग्रे पठिष्यते। चक्रम् अस्य अस्ति मत्वर्थप्रकरणे, अत्रैव तद्धितेष्वेव मत्वर्थप्रकरणे पठिष्यते। पूर्वमसकृतचर्चा अपि जाता वर्तते। चक्रम् अस्य अस्ति अथवा चक्रम् अस्मिन् अस्ति, अस्य अस्ति इत्येव युज्यते। सः चक्री, चक्रशब्दात् अत इनिठनौ इत्यनेन इनि इति प्रत्ययः भवति। तस्य इकारस्य लोपः भवति, इन् इत्येव अवशिष्यते। का स्थितिः जायते? चक्र इन् इति। समीचीनं। चक्र इन् इत्यवस्थायां नैव मया किञ्चित् दोषः आचरितः, परिष्करोमि। चक्रम् अस्य अस्ति अथवा चक्रम् अस्मिन् अस्ति इत्यस्मिन् अर्थे नैव सत्यं, सम्यगेव वदन्नस्मि। आदौ अस्माभिः चक्रिन् इति शब्दः खलु साधनीयः, तदनन्तरं तस्मात् अपत्यार्थकः प्रत्ययः अणं भविष्यति। भवतु, नाम सम्यगेव उच्यमानमस्ति, अहमेव भ्रान्तः। पुनः वदामि। चक्रम् अस्मिन् अस्ति इति चक्रिन्, तर्हि चक्रशब्दात् इनि प्रत्ययः अत इनिठनौ किम् अवशिष्यते? चक्र इन्। भत्वात् चक्र इत्यत्र विद्यमानः यः अन्त्यः अकारः, तस्य लोपः भवति। चक्र अर्थात् चक्र इन् मेलनेन चक्रिन् इति मूलशब्दः निर्मितः भवति। प्रथमा विभक्तौ चक्री, चक्रिणौ, चक्रिणः इत्येवं रूपाणि भवन्ति। अस्य चक्रिणः अपत्यम् इत्यस्मिन् अर्थे अधुना अणप्रत्ययः कर्तव्यः। केन? तस्यापत्यम् इत्यनेन। का स्थितिः जायते? चक्रिन् अ आदिवृद्धिः भवति। चाक्रिन् अ केन? तद्धितेषु चामादेः इत्यनेन आदिवृद्धिः। इदानीं पश्यन्तु अत्र अवधानेन। चाक्रिन् इत्यत्र यः इन् वर्तते किल, सः संयोगादिः वर्तते। तस्य आरम्भे कयोः वर्णयोः संयोगः वर्तते इति चेत् कर, चक्र इत्यत्र कर, करेफयोः संयोगः वर्तते। अतः अयम् इन् संयोगादिः वर्तते। अस्माच्च परतः अण अपि वर्तते। अतः अत्र नस्तद्धिते इत्यनेन यः टिलोपः प्राप्यमाणः आसीत्, नान्तस्य पदस्य भस्य टेर्लोपः स्यात् तद्धिते परतः सः न भवति। कुतः? संयोगादिश्च इत्यनेन सूत्रेण प्रकृतिभावः तत्र भवति। अतः चाक्रिन् चाक्रिन अट्कुपाङ्नुं व्यवायेपि इत्यनेन सूत्रेण अणत्वं भवति। चाक्रिण सुप्रत्ययः सस्य ऋत्वे विसर्गे सति चाक्रिणः इति प्रयोगः भवति। एवमेव तेषु प्रातिपदिकेषु येषु भवन्तः संयोगादित्वम् इनः पश्यन्ति, समीचीनम्। अपि च अण इति परतः भवति, तदा निश्चयेन तत्र टिलोपः न कर्तव्यः नकारान्तस्य तस्य शब्दस्य।
अन्यानि अपि उदाहरणानि अत्र द्रष्टुं शक्यन्ते। तत्र वृत्तिकारः शाङ्खिनः अपत्यं शाङ्खिनः क्षन्तव्यः शङ्खिनः अपत्यं शाङ्खिनः। तत्र ङखयोः संयोगः वर्तते इनः प्राक्। तत्र मद्रिणः अपत्यं माद्रिणः, तत्र दरेफयोः संयोगः वर्तते। ततः वज्रिणः अपत्यं वाज्रिणः, तत्र जरेफयोः संयोगः वर्तते इति अवधानं तत्र अस्माभिः कर्तव्यम् इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। पश्यन्तु, प्रकरणसम्बद्धम् अपि वर्तते। यथा अपत्यार्थे चाक्रिणः इति अस्माभिः साधितं, पुनश्च तत्सम्बद्धम् अत्र संयोगादिश्च इति सूत्रमपि इन् इत्यस्य प्रकृतिभावविधायकं सूत्रमपि पठितम्। अतः समुचितम् अवसरं दृष्ट्वा इमानि प्रकृतिभावविधायकानि कानिचन सूत्राणि षष्ठाध्यायस्थानि अग्रे इतोपि उच्यमानानि सन्ति ग्रन्थकारेण। समीचीनम्। इदानीं पुनः पश्यन्तु, षड्षष्ट्युत्तरशततमं सूत्रं संयोगादिश्चेति पठितम्। इदानीं पुनः इतः कूर्दनं कृत्वा साक्षात् अग्रे गच्छति। सप्ततितमं सूत्रं नाम सप्तत्यधिकशततमं सूत्रं प्रति गच्छति। संयोगादिश्च अन् यचाभावकर्मणोः आत्माध्वानौखे नम पूर्वे पत्ये नम पूर्वोपत्ये वर्मणः। तदग्रे पठिष्यते। ब्राह्मो जातौ कार्मस्ताच्छील्ये। सत्यं नैव, तदेव इदानीं पठ्यते। किं सूत्रमग्रिमं नम पूर्वोपत्ये वर्मणः इति। तर्हि साक्षात् इदानीं सप्तत्युत्तरशततमं सूत्रं प्रति गतवान् ग्रन्थकारः। समीचीनम्। अत्रापि अपत्यसम्बन्धः वर्तते। अतः एतदपि सूत्रं सः गृह्णाति अत्र व्याख्यातुम्। अस्तु, सूत्रस्य पदच्छेदः पदपरिचयः तु कर्तव्यः। तत्र न इति अव्ययपदं भवति। म पूर्वः इति प्रथमान्तं पदं भवति। अपत्ये इति सप्तम्यन्तं पदं भवति। अवर्मणः इति अवर्मन् इति शब्दस्य षष्ठीविभक्तेः एकवचनान्तं पदं भवति। आहत्य 4 पदानि अस्मिन् सूत्रे वर्तन्ते। पदानां विग्रहः द्रष्टव्यः। मपूर्वः, तत्र मकारः पूर्वः यस्य सः, अथवा मः पूर्वः यस्य सः मपूर्वः, एवं खलु। सः अन् अत्र गृहीष्यते, तदग्रे स्पष्टी भविष्यति। नाम मपूर्वः कः अत्र? अन्। यथा गतसूत्रे संयोगादिश्च इत्यत्र सः संयोगादिः अपेक्षितः भवति स्म। कः? इन्। तर्हि अत्र अन् अपेक्षितः कीदृशः? मपूर्वः इति। न वर्म अवर्म, तस्य अवर्मणः, नै तत्पुरुषसमासः अत्र भवति। अन् इति अनुवर्तते। इनण्यनपत्ये ततः अणि इति अनुवर्तते। प्रकृत्यै काचित्यतः प्रकृत्या इत्यनुवर्तते। भस्य अङ्गस्य इति अधिकारद्वयमपि अत्र लभ्यते। समीचीनम्। तत्र सूत्रार्थः द्रष्टव्यः। तदर्थं ग्रन्थस्य मूलं पश्यन्तु। म पूर्वः अन्, नाम सः अन् यस्मात् पूर्वं म भवति। समीचीनम्।
प्रकृत्या न एतेन निषेधः क्रियमाणः वर्तते। यथा सूत्रे एव न इति पठितं। प्रकृत्या न नाम तस्य अन् इत्येतावतः भागस्य अन् इत्यादिभिः सूत्रैः यदि कैश्चित् अथवा इत्यादिषु सूत्रेषु केनचन सूत्रेण प्रकृतिभावः प्राप्यमाणः अस्ति तर्हि सः प्रकृतिभावः न कदा न नाम प्रकृत्या न स्यात्। अग्रे कथयति अपत्ये अणि नाम अपत्यार्थकः अणप्रत्ययः यदा परतः भवति तदा। समीचीनम् इति सूत्रार्थः। इति सूत्रार्थस्य कश्चन देशः व्याख्यातः। तत्र कश्चन निषेधोऽपि वर्तते। तद्यद्यपि प्रत्युदाहरणे स्फुटीभविष्यति, परन्तु तदपि अधुना सामान्येन वयं जानीमः। अवर्मणः नाम वर्मन् इति शब्दविषये एषा व्यवस्था नास्ति। तत्र तु प्रकृतिभावः भविष्यत्येव। समीचीनं। तर्हि इति सूत्रार्थः भवति। अधुना वयम् उदाहरणं प्रविशामः। मूले पश्यन्तु भाद्रसामः इति उदाह्रियते। समीचीनं। तत्र विग्रहः कथम् इति चेत् भाद्रसाम्नः अपत्यं पुमान् इति विग्रहः। अत्र मूलशब्दः भवति भद्रसामन्। मया कथं विग्रहः उक्तः भाद्रसाम्नः इति न, भद्रसाम्नः अपत्यं पुमान्। तदेव व्याख्यातारं पश्यन्तु, सः अपि कथयन् अस्ति। भद्रसाम्नः अपत्यम् इति विग्रहः भवति। समीचीनं। तर्हि भद्रसामन् इति अन् अस्ति अस्य अन्ते इति अवधानं कर्तव्यं। भद्रसामन् इत्यस्मात् शब्दात् तस्यापत्यम् इत्यनेन अपत्यार्थे अण इति प्रत्ययः भवति। समीचीनं। कथयति अणि टिलोपः नाम अणि परतः नस्तद्धिते इति सूत्रं प्रवर्तते। तेन अत्र टिलोपः भवति। तर्हि का स्थितिः लभ्यते? आदिवृद्धिरपि भवति। भाद्रसाम अ भाद्रसाम इत्यवस्थायां सुप्रत्ययः सस्य ऋत्विसर्गे सति भाद्रसामः इति सिद्ध्यति। समीचीनं। ततः अग्रे कथयति अनोमपूर्वत्वान्न प्रकृतिभावः। समीचीनम्। अत्र प्रकृतिभावः प्राप्यमाणः आसीत्। केन? अन् इत्यनेन सूत्रेण, यत् सूत्रम् अस्माभिः पठितं। यदि प्रकृतिभावः भवति स्म तर्हि भाद्रसामनः इति प्रयोगः भवति स्म। यथा राजनः इति साधितं खलु तत्र, परन्तु तत्र अर्थभेदः अस्ति। अत्र तु केवलः अपत्यार्थः विवक्षितः। तर्हि भाद्रसामनः इति प्रयोगः भवति स्म, परन्तु प्रयोगः अपेक्षितः भाद्रसामः इत्येव, नाम टिलोपः अत्र अपेक्षितः। तर्हि अत्र आदौ अन् इत्यनेन अत्र आदौ नस्तद्धिते इत्यनेन टिलोपः प्राप्तः भवति। तस्य निषेधः अथवा तस्य प्रकृतिभावत्वेन अन् इति प्राप्तः भवति। पुनः प्रकृतिभावस्यापि अत्र निषेधः नाम पूर्वोपत्त्यवर्मणः इति आरब्धः भवति। वयं पश्यन्तः स्मः यत् भद्रसामन् इत्यत्र यः अन् वर्तते सः मपूर्वः वर्तते। तस्मात् पूर्वं मकारः अस्ति। समीचीनम्। अतः तस्य टेः प्रकृतिभावः न भवति, अपि तु लोपः एव भवति। अतः भाद्रसामः इति रूपं साध्यते। समीचीनम्। तत्र वृत्तिकारेण तु तत्र सुषाम्णः अपत्यं सौषामः
चन्द्रसाम्नः अपत्यं चान्द्रसामः इत्येवम् उदाहृतं वर्तते। अतः अन्यानि उदाहरणानि अवश्यम् अस्माभिः द्रष्टव्यानि। तदर्थम् अवश्यम् अस्माभिः वृत्तिग्रन्थः अपि यदि शक्यते तर्हि पुरतः स्थापनीयः, अर्थात् काशिकाग्रन्थः। अद्यतनपाठे एतावदेव भवतु। अत्रैव मङ्गलं। मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितप्रकरणस्यास्य 31 पाठः अपि समाप्तिं गतः। अग्रिमे पाठे पुनः मिलामः। नमः सर्वेभ्यः श्रोतृभ्यः।